ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। ॐ श्री सद्गुरुभ्यो नमः। ॐ ध्यायामि चिन्मयानन्दं गुरुदेवं महामतिं प्रेमपूर्णं क्रियाशीलं सदा लोकहिते रतं कृपालुं सुन्दराकारं समर्थं सत्यदर्शिनं वाचा तत्त्वप्रकाशिन्या शोकमोहविनाशिनम्। ॐ श्री चिन्मय सद्गुरवे नमः। श्रीकृष्ण शरणं मम। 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 शरणं मम। शरणं मम। शरणं मम। शरणं मम। श्री कृष्णचंद्र भगवान की जय। Hari Om, a very warm welcome. Let's proceed. Om Yam Brahma Varunendra Rudra Marutah स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुःसुरासुरगणाः देवाय तस्मै नमः। देवाय तस्मै नमः। ॐ श्री परमात्मने नमः। अथ षोडशोऽध्यायः। Yesterday's portion we will chant together. Shri भगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वं मार्दवं ह्रीरचापलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत। दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव। द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचन्नापि चाचारः न सत्यं तेषु विद्यते। असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्। Please repeat from here. एतान् दृष्टिमवष्टभ्य एतान् दृष्टिमवष्टभ्य एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः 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 प्रभवन्त्युग्रकर्माणः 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 क्षयाय जगतो हिताः क्षयाय जगतो हिताः क्षयाय जगतो हिताः। एतान् दृष्टिमवष्टभ्य एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः। प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। क्षयाय जगतो हिताः। एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। काममाश्रित्य दुष्पूरम् काममाश्रित्य दुष्पूरम् काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः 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 मोहाद् गृहीत्वा सद्ग्राहान् मोहाद् गृहीत्वा सद्ग्राहान् मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः प्रवर्तन्ते शुचिव्रताः प्रवर्तन्ते शुचिव्रताः। काममाश्रित्य दुष्पूरम् काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः प्रवर्तन्ते शुचिव्रताः। काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः। काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः। चिन्तामपरिमेयाञ्च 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 प्रलयान्तामुपाश्रिताः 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 कामोपभोगपरमा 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 एतावदिति निश्चिताः एतावदिति निश्चिताः एतावदिति निश्चिताः। चिन्तामपरिमेयाञ्च चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः प्रलयान्तामुपाश्रिताः कामोपभोगपरमा कामोपभोगपरमा एतावदिति निश्चिताः। एतावदिति निश्चिताः। चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः। कामोपभोगपरमा एतावदिति निश्चिताः। चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः। कामोपभोगपरमा एतावदिति निश्चिताः। आशापाशशतैर्बद्धाः। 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 कामक्रोधपरायणाः। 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 ईहन्ते कामभोगार्थम्। ईहन्ते कामभोगार्थम्। ईहन्ते कामभोगार्थम्। अन्यायेनार्थसञ्चयान्। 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 आशापाशशतैर्बद्धाः। आशापाशशतैर्बद्धाः। कामक्रोधपरायणाः। कामक्रोधपरायणाः। ईहन्ते कामभोगार्थम्। ईहन्ते कामभोगार्थम्। अन्यायेनार्थसञ्चयान्। अन्यायेनार्थसञ्चयान्। आशापाशशतैर्बद्धाः। कामक्रोधपरायणाः। ईहन्ते कामभोगार्थम्। अन्यायेनार्थसञ्चयान्। आशापाशशतैर्बद्धाः। कामक्रोधपरायणाः। ईहन्ते कामभोगार्थम्। अन्यायेनार्थसञ्चयान्। इदमद्य मया लब्धम्। इदमद्य मया लब्धम्। इदमद्य मया लब्धम्। इमं प्राप्स्ये मनोरथम्। इमं प्राप्स्ये मनोरथम्। इमं प्राप्स्ये मनोरथम्। इदमस्तीदमपि मे। इदमस्तीदमपि मे। इदमस्तीदमपि मे। भविष्यति पुनर्धनम्। भविष्यति पुनर्धनम्। भविष्यति पुनर्धनम्। इदमद्य मया लब्धम्। इदमद्य मया लब्धम्। इमं प्राप्स्ये मनोरथम्। इमं प्राप्स्ये मनोरथम्। इदमस्तीदमपि मे। इदमस्तीदमपि मे। भविष्यति पुनर्धनम्। भविष्यति पुनर्धनम्। इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम्। इदमस्तीदमपि मे भविष्यति पुनर्धनम्। इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम्। इदमस्तीदमपि मे भविष्यति पुनर्धनम्। असौ मया हतः शत्रुः। असौ मया हतः शत्रुः। असौ मया हतः शत्रुः। हनिष्ये चापरानपि। हनिष्ये चापरानपि। हनिष्ये चापरानपि। ईश्वरोऽहमहं भोगी। ईश्वरोऽहमहं भोगी। ईश्वरोऽहमहं भोगी। सिद्धोऽहं बलवान् सुखी। सिद्धोऽहं बलवान् सुखी। सिद्धोऽहं बलवान् सुखी। असौ मया हतः शत्रुः। असौ मया हतः शत्रुः। हनिष्ये चापरानपि। हनिष्ये चापरानपि। ईश्वरोऽहमहं भोगी। ईश्वरोऽहमहं भोगी। सिद्धोऽहं बलवान् सुखी। सिद्धोऽहं बलवान् सुखी। असौ मया हतः शत्रुः। हनिष्ये चापरानपि। ईश्वरोऽहमहं भोगी। सिद्धोऽहं बलवान् सुखी। असौ मया हतः शत्रुः। हनिष्ये चापरानपि। ईश्वरोऽहमहं भोगी। सिद्धोऽहं बलवान् सुखी। आढ्योऽभिजनवानस्मि। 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 कोऽन्योऽस्ति सदृशो मया। कोऽन्योऽस्ति सदृशो मया। कोऽन्योऽस्ति सदृशो मया। यक्ष्ये दास्यामि मोदिष्य। यक्ष्ये दास्यामि मोदिष्य। यक्ष्ये दास्यामि मोदिष्य। इत्यज्ञानविमोहिताः। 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 आढ्योऽभिजनवानस्मि। आढ्योऽभिजनवानस्मि। कोऽन्योऽस्ति सदृशो मया। कोऽन्योऽस्ति सदृशो मया। यक्ष्ये दास्यामि मोदिष्य। यक्ष्ये दास्यामि मोदिष्य। इत्यज्ञानविमोहिताः। इत्यज्ञानविमोहिताः। आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया। यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः। आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया। यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः। अनेकचित्तविभ्रान्ताः। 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 मोहजालसमावृताः। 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 प्रसक्ताः कामभोगेषु। प्रसक्ताः कामभोगेषु। प्रसक्ताः कामभोगेषु। पतन्ति नरकेषु च। पतन्ति नरकेषु च। पतन्ति नरकेषु च। अनेकचित्तविभ्रान्ताः। अनेकचित्तविभ्रान्ताः। मोहजालसमावृताः। मोहजालसमावृताः। प्रसक्ताः कामभोगेषु। प्रसक्ताः कामभोगेषु। पतन्ति नरकेषु च। पतन्ति नरकेषु च। अनेकचित्तविभ्रान्ताः। मोहजालसमावृताः। प्रसक्ताः कामभोगेषु। पतन्ति नरकेषु च। अनेकचित्तविभ्रान्ताः। मोहजालसमावृताः। प्रसक्ताः कामभोगेषु। पतन्ति नरकेषु च। Today's portion we will chant together. Please join. एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहाद्गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः। चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः। कामोपभोगपरमा एतावदिति निश्चिताः। आशापाशशतैर्बद्धाः कामक्रोधपरायणाः। ईहन्ते कामभोगार्थं अन्यायेनार्थसञ्चयान्। इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम्। इदमस्तीदमपि मे भविष्यति पुनर्धनम्। असौ मया हतः शत्रुः हनिष्ये चापरानपि। ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी। आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया। यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः। अनेकचित्तविभ्रान्ताः मोहजालसमावृताः। प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्री गुरुभ्यो नमः। हरिः ॐ।